श्रीमद्भागवतम् ऐन्दवद् स्कन्दम् 20वद् अध्यायम्। अथ विंशोऽध्यायः। श्रीशुक उवाच। अथ परं प्लक्षादीनां प्रमाणलक्षणसंस्थानतो वर्षविभाग उपवर्ण्यते। जम्बुद्वीपोऽयं यावत् प्रमाणविस्तारस्तावता क्षरोदधिना परिवेष्टितो यथा मेरुर्जम्वाक्येन लवणोदधिरपि ततो द्विगुणविशालेन प्लक्षाख्येन परिक्षिप्तो यथा परिका बाह्योपवनेन प्लक्षो जम्बुप्रमाणो द्विपाख्याकरो हिरण्मय उत्थितो यत्राग्निरुपास्ते सप्तजिह्वस्तस्याधिपतिः प्रियव्रतात्मज युग्मजिह्वः स्वं द्वीपं 7 वर्षाणि विभज्य 7 वर्षाणामभ्य आत्मजेभ्य आकलय्य स्वयमात्मा लोकेनापारापराम शिवं यवसं सुभद्रं शान्तं क्षेमम् अमृतम् अभयमिति वर्षाणि तेषु गिरयो नद्यश सप्तैवाभिज्ञाताः। मणिकूडो वज्रकूड इन्द्रसेनो ज्योतिष्मान् सुपर्णो हिरण्येष्टिवो मेघमाला इति सेदुशैलाः अरुणा नृणाम् अंगिरसि सावित्री सुप्रभाता ऋतंबरा सत्यंबरा इति महानद्यः यासां जलोपस्पर्शेन विद्युत रजस्तमसो हंसपतंगोर्द्वयान् सत्याङ्ग संन्यास सत्वरो वर्णाः सहस्रायुषो विबुधोपम संदर्शन प्रजननाः स्वर्गद्वारं त्रय्या विद्यया भगवन्तं त्रयीमयं सूर्यमात्मानं यजन्ते प्रत्नस्य विष्णो रूपं यत्सत्य शर्तस्य ब्रह्मणः अमृतस्य च मृत्योश्च सूर्यमात्मानं ईमहिति लक्षादिषु पञ्चषु पुरुषाणाम् आयुरिन्द्रियमोजः सहोबलं बुद्धिर्विक्रम इति च सर्वेषामोत्पत्तिः चित्तिरविशेषेण वर्तते। प्लक्षः स्वसमाने नेक्षुर् असोदनावृतो यथा तथा द्विपोऽपि शाल्मलो द्विगुणविशालः समानेन सुरोदे नावृतः परिवृङ्क्ते यत्र ह वै शाल्मली प्लक्षयामा यस्यां वावकिल निलयामाहि भगवद्दशन्दस्तुतः पदत्रिराजस्य सा द्विपहुदये उपलक्ष्यते तद्वीपाधिपतिः प्रियव्रतात्मजो यज्ञबाहुः स्वसुतेभ्यः सप्तभ्यस्तन्नामानि 7 वर्षाणि व्यपजत् सुरोचनं सौमनस्यं रमणकं देववर्षं पारिपत्रम् आभ्यायनम् अभिज्ञातमिति तेषु वर्षात्रयो नद्यश सप्तैवाभिज्ञाताः स्वरसः शतशृङ्गो वामदेवः कुन्दो मुकुन्दः पुष्पवर्षः सहस्रश्रुतिरितिः अनुमतिः सीनिवाली सरस्वती गुहु रजनी नन्दाराकेति तद्वर्षपुरुषाः श्रुतधर वीर्यधर वसुन्धरेशन्धर सम्या भगवन्तं वेदमयं सोममात्मानं वेदेन यजन्ते स्वगोभिः पितृदेवेभ्यो विभजन् कृष्णशुक्लयोः प्रजानां सर्वासां राजन्दः सोमो न आस्विति एवं सुरोधात् बहिस्तद् द्विगुणः समानेनावृतो घृतोद्देन यथा पूर्वः कुशद्वीपो यस्मिन् कुशस्तम्भो देवकृतः तद्विपाक्य करो ज्वलन इव परः सशस्पराशिषा दिशो विराजयति
तद्वीपपतिः प्रयैव्रतो राजन् हिरण्यराता नाम स्वं द्वीपं सब्दभ्य स्वपुत्रेभ्यो यथा भागं विभज्य स्वयं तप आतिष्ठत वसुवसुधा न दृढ ऋषिणाभि गुप्तस्तुद्य व्रत विविक्तवामदेव नामभ्यः तेषां वर्षेषु सीमागिरयो नद्यश्चाभिज्ञाताः सप्त सप्तैव शक्रश्चतुशृङ्गः कपिलश्चित्रकूटो देवानीक ऊर्ध्वरोमो द्रविण इति रसकुल्या मधुकुल्या मित्रविन्दा श्रुतविन्दा देवगर्भा कृतच्युता मन्द्रामालेति यासां पयोभिः कुशद्वीपौकसः कुशलकोविदाभिः युक्तकुलकसंज्ञा भगवन्तं जातवेदसरूपिणं कर्मकौशलेन यजन्ते परस्य ब्रह्मणः साक्षात् जातवेदोऽसि हव्यवाट् देवानां पुरुषाङ्गानां यज्ञेन पुरुषं यजेति तथा कृतोदात् बहिः क्रौञ्चद्वीपो द्विगुणः स्वमानेन क्षीरोदेन परित उपकृप्तो वृथो यथा कुशद्वीपो घृतोदेन यस्मिन् क्रौञ्चो नाम पर्वतराजो द्वीपनाम निर्वर्तक आस्ते योऽसो गुहप्रहरणोन्मतीत नितम्ब कुञ्जोऽपि क्षीरोतेन शिच्यमानो भगवता वर्णेनाभि गुप्तो विभयो बभूव तस्मिन्नपि प्रयव्रतो घृतपृष्ठो नामाधिपतिः स्वेद्वीपे वर्षाणि सप्त विभज्य तेषु पुत्रनामासु सप्त रिक्तातान् वर्षपान् निवेश्य स्वयं भगवान् भगवतः परमकल्याणयशस आत्मभूतस्य हरेः शरणारविन्दम् उपजगाम आमो मधुरुहो मेघपृष्ठः सुधामा भ्राजिष्ठो लोहितार्णो वनस्पतिरिति घृतपृष्ठ सुतास्तेषां वर्षगिरय सप्त सप्तैव नत्यशाभिज्ञाता शुक्लो वर्धमानो भोजन उपपर्हिनो नन्दो नन्दनः सर्वतो भद्र इति अभया अमृतौघा आर्यका तीर्थवती वृत्तिरूपवती पवित्रवती शुक्लैति यासाम् अम्ब पवित्रम् अमलम् उपयुञ्जानाः पुरुषऋषभद्रविना देवकसंज्ञा वर्षपुरुष अपोमयं देवमपां पूर्णेनाञ्जलिना यजन्ते आपपुरुषवीर्याः स पुनन्ति भूर्भुवः तानः पुनितामिवग्निः स्पृशदमात्मना भुव इति एवं पुरस्तात् क्षीरोद्धात्परित उपवेशित शागद्वीपो 32,00,000 समानेन च दधिमण्डोदेन परितो यस्मिन् शाको नाम महिरुहः स्वक्षेत्रव्युपदेशको यस्य ह महासुरभि गन्धस्थं द्वीपम् अनुवासयति तस्याभि प्रयव्रत एवाधिपतिर्नाम्नो मेधातिथिः सोऽपि विभज्य 7 वर्षाणि पुत्रनामानि तेषु स्वात्मजान् पुरोजव मनोजव पवनमान धूम्रनीक चित्ररेप बहुरूप विस्तार समज्ञान्निताप्याति पतिं स्वयं भगवती अनन्त आवेशित मतिस्थ पोवनं प्रविलेशः एतेषां वर्षमर्यादागिरयो नद्यश सप्त सप्तैव ईशान उरुशृङ्गो बलभद्रः शतकेशाः सहस्रस्रोतौ देवपालो महानस इति अनघायुर्ता उपयस्पृष्टिः अपराजिता पञ्चपदी सहस्रश्रुति निजत्रुतिरिति तद्वर्ष पुरुष ऋतव्रत सत्यव्रत दानव्रतानुव्रतनामानो भगवन्तं वाय्वात्मकं प्राणायाम विधूत रजस्तमस परम समाधिना यजन्ते अन्तःप्रविश्य भूतानि यो बिभत्यात्मके दुभिः
अन्तर्यामीश्वर साक्षात् पादो नो यद्वशे स्फुटम् एवमेव धतिमण्डोधात्परतः पुष्करद्वीपस्ततो द्विगुणायामः समन्तत उपकल्पितः समानेन स्वाद्योतकेन समुद्रेण बहिरावृतो यस्मिन् बृहत्पुष्करं ज्वलनशिखामलकनकपत्रायुतायुधं भगवतः कमलासनस्य स्याद् यासनं परिकल्पितम् तद्वीपमध्ये मानोसत्तरनामैक येवार्वाचिन पराचीन वर्षयोर्मर्यादाचलो अयुत योज नोच्रायायमो यत्र तु शतश्रुषु दिक्षु चत्वारि पुराणि लोकपालानमिन्द्रादीनां यदुपरिष्टात् सूर्यतरस्य मेरुं परिभ्रमतः संवत्सरात्मकं चक्रं देवानाम होरात्राभ्यां परिभ्रमति तद्वीपस्याभ्यधिपति प्रयव्रतो वीतिहोत्रो नामैतस्यात्मजो रमणगदातकी नामनो वर्षपति नियुज्य स स्वयं पूर्वजवत् भगवत् कर्मशील एवास्ते तद्वर्षपुरुषा भगवन्तं ब्रह्मरूपिणं कर्मकेन कर्मणा आराधयन्ति तं शोदाहरन्ति यत्तत्कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनोर्चयेतो येगान्तमद्वयं शान्तं तस्मै भगवते नमः इति ऋषिरुवाच ततः परस्ताल्लोका लोकनामशालो लोकलोके योरन्तराले परित उपक्षिप्तः यावन् मानसोत्तर मेर्वोरान्तरं तावती भूमिः काञ्चने अन्या अदर्शक तलोपमा यस्यां प्रहितः पदार्थो न कथञ्चित् पुनः प्रतिम् उपलभ्यते तस्मात् सर्वसत्त्वपरिहृदासीत् लोकालोक इति समाख्या यथानेनाचलेन लोकालोकस्यान्तर्वर्ती नावस्थाप्यते स लोकत्रयान्ते परित ईश्वरेण विहितो यस्मात् सूर्यादीनां ध्रुवापवर्गाणां ज्योतिर्गणानां कपस्तयोर्वाचीनां हि त्रिन्लोकाना वितन्वाना न कदाचित् पराचीना भवितुमुत्सहन्ते तावदुन्नहनायामः एतावान् श्लोकविन्यासे मानलक्षणसंस्थाभिः विचिन्तितः कविभिः स तु 50,000,000,000 भूगोलस्य तुरीयभागोऽयं लोकालोकाचलः तदुपरिष्टात् शतश्रुश्वाशास्व आत्मवयोनि अखिल जगत् गुरुनादिनिवेशिता ये द्विरदपतय ऋषभः पुष्करचूडो वामनो अपराजित इति सकललोकस्थितिहेतवः तेषां स्वविभूतीनां लोकपालानां च विविधवीर्योपबृंहणाय भगवान् परममहापुरुषो महाविभूतिपतिः अन्तर्याम्यात्मनो विशुद्धसत्त्वं धर्मज्ञानवैराग्यम् ऐश्वर्य अद्युष्ट महासिद्ध्यो उपलक्षणं विश्वक्सेनादिभिः स्वपार्षदप्रवरैः परिवारितो निजवारायुधोपशोभितैर्निजभुजदण्डैः सन्तारयमानस्तस्मिन् गिरिवरे समन्तान् सकललोकस्वस्थय आस्ते अकल्पमेवं वेषं गत एष भगवान् आत्मयोगमायया विरचित विविध लोकयात्रा गोपिता यर्थः योऽन्तर्विस्तार एतेन ह्यलोकपरिमाणां च व्याख्यातं यद्बहिर्लोकालोकाचलात् तत्परस्तात् योगेश्वर गतिं विशुद्धा मुदाहरन्ति अण्डमध्यगतसूर्यो द्यावा भूम्योर्तयदन्तरम् सूर्याण्डगोलयोर्मध्ये कोट्यस्युपञ्चविंशतिः मृतेण्डयेष एतस्मिन् यदभूत्ततो मार्दण्ड इति व्यपदेशः हिरण्यगर्भ इति यद्धिरण्याण्डसमुद्भवः सूर्येण हि विभजयन्ते दिशकं द्यौर्महिभिधा
स्वर्गापवर्गो नरकासुरकांसि च सर्वशः देवतिर्यं मनुष्याणां सरिसृपसविरुधां सर्वजीवनिकायानां सूर्य आत्मदृगीश्वरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे भुवनकोशवर्णेन समुद्रवर्षसन्निवेश परिमाणलक्षणो नाम विंशोऽध्यायः। श्रीहरिये नमः। श्रीहरिये नमः। श्रीहरिये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।